अथ तृतीयकाण्डे तृतीयः प्रश्नः प्रारम्भः। ओम अग्ने तेजस्विन् तेजस्वी त्वं देवेषु भूयास्तेजस्वन्तं मामाजुष्मन्तं वर्चस्वन्तं मनुष्येषु कुरु दीक्षादी चत्वा तपतश्च तेजसे जुहोमि तेजो वितसि तेजो मामाहासीन् माहं तेजो हासिषं मामां तेजो हासीदिन्द्रौजस्विन्नोजस्वी त्वं देवेषु भूया ओजस्वन्तं मामाजुष्मन्तं वर्चस्वन्तं मनुष्येषु कुरु ब्रह्मणश्च त्वा क्षत्रस्य चौजसे जुहोम्यो जो विदसि ओजसे जुहोम्यो जो विदस्योजो मामाहासीन् माहमोजो हासिषं मामामोजो हासीत् सूर्यभ्राजस्त्वन् भ्राजस्वी त्वं देवेषु भूया भ्राजस्वन्तं मामाजुष्मन्तं वर्चस्वन्तं मनुष्येषु कुरु वायोश्च त्वा पाञ्चभ्राजसे जुहोमि सुवर्विदसि सुवर्मामाहासीन् माहगुं सुवर्हासिषं मामागुं सुवर्हासीन् मयि मेधां मयि प्रजां मयि यज्ञस्तेजो दधातु मयि मेधां मयि प्रजां मयीन्द्रगिन्द्रियं दधातु मयि मेधां मयि प्रजां मयि सूर्यो भ्राजो दधातु वायुर्हिं कर्ताग्निः प्रस्तोता प्रजापतिः साम बृहस्पतिरुद्गाता विश्वे देवा उपगातारो मरुतः प्रतिहर्तार इन्द्रो निधनन्ते देवाः प्राणभृतः प्राणं मयि दधत्वेतद्वै सर्वमध्वर्युरुपातृन्नुद्गातृभ्य उपाकरोति ते देवाः प्राणभृतः प्राणं मयि दधत्वेतद्वै मयि दधत्वित्याहैतदेव सर्वमात्मन् धत्त इडा देवहूर्मनुर्यज्ञनीर्बृहस्पतिरुक्था मदानि शगुंसि षद्विश्वे देवाः सोक्तवाचः पृथिवीमातर् मामाहि गुंसैर्मधुमनिष्के मधुजनिष्के मधुवक्ष्यामि मधुवदिष्यामि मधुमदीन् देवेभ्यो वाचमुद्यासगो शुश्रूषेण्यां मनुष्येभ्यस्तम्मा देवा अवन्तु शोभायै पितरो न मदन्तो वसवस्त्वा प्रबृहन्तु गायत्रेण छन्दसाग्नेः प्रियं वात उपेहि रुद्रास्त्वा प्रबृहन्तु त्रैष्टुभेन छन्दसेन्द्रस्य प्रियं वात उपेह्यादित्यास्त्वा प्रबृहन्तु जागतेन छन्दसा विश्वेषां देवानां प्रियं वात उपेहि मान्दासु ते शुक्रशुक्रमाधू नोमि बन्धनासु कोतनासु नूतनासु रेशीषु मेषीषु वासीषु विश्वभृत्सु माध्वीषु ककुहासु शक्वरेषु शुक्रासु ते शुक्रशुक्रमाधू नोमि शुक्रं ते शुक्रेण गृह्णाम्यन्धो रूपेण सूर्यस्य रश्मिभिः आस्मिन्नुग्रा अचुच्यवृदिवो धारा असश्चत ककुहगुं रूपं वृषभस्य रोचते बृहत्सोमः सोमस्य पुरोगाः शुक्रस्य पुरोगाः इत्ते सोमादाभ्यन्नाम जागृवि तस्मै ते सोमसोमाय स्वाहोषिक्त्वं देव सोमगायत्रेण छन्दसाग्नेः प्रियं पाथो अपीहि वशी त्वं देव सोमत्रैष्टुभेन छन्दसेन्द्रस्य प्रियं पाथो अपीह्यस्मत्सखा त्वं देव सोमजागतेन छन्दसा विश्वेषां देवानां प्रियं पाथो अपीह्यानः प्राणजेतु परावतान्तरिक्षाद्दिवस्परी आयुः पृथिव्याध्यमृतमसि प्राणाय त्वा इन्द्राग्निमे वर्चः कृणुतां वर्चः सोमो बृहस्पतिः वर्चो मे विश्वे देवा वर्चो मे धत्तमश्विना तधन्वे वा यदीमनुवोचद्ब्रह्माणि वेरुतत् परिविश्वानि काव्यानेमिश्चक्रमिवाभवत् एतद्वा अपान्नामथेयं गुह्यं यदा था वा मान्दासु ते शुक्रशुक्रमाथो नोमीत्याहापामेव नामथेयेन गुह्येन दिवो वृष्टिमवरुन्धे शुक्रं ते शुक्रेण गृह्णामीत्याहैतद्वा अह्नो रूपं यद्रात्रिः सूर्यस्य रश्मयो वृष्ट्या ईशतेऽह्नदेव रूपेण सूर्यस्य रश्मिभिर्दिवो वृष्टिं च्यावजत्यास्मिन्नुग्रा अचुच्यवरित्याह यथा गजुरेवैतत्ककुहगुं रूपं वृषभस्य रोचते बृहदित्याहैतद्वा अस्य ककुहगुं रूपं यद्वृष्टि रूपेणैव वृष्टिमवरुन्धे यत्ते सोमादाभ्यन्नाम जागृवीत्याहैषः वै हविषा हविर्यजति योदाभ्यं गृहीत्वा सोमाय जहोति परावाजेतस्याजः प्राणजेत योगं संगृह्णात्यानः प्राणजेतु परावतगित्या हाजुरेव प्राणमात्मं धत्ते मृतमसि प्राणायत्वेति हिरण्यमभिव्यनित्यमृतं वै हिरण्यमायुः प्राणो मृतेनैवायुरात्मं धत्ते शतमानं भवति शतायुः पुरुषः शतेन्द्रिय आयुष्केवेन्द्रये प्रतितिष्ठत्यप उपस्पृशति भेषजं वा आपो भेषजमेव कुरुते वायुरसि प्राणो नाम सवितुराधिपत्ये पानं मेधाश्चक्षुरसि श्रोत्रन्नाम धातुराधिपत्य आयुर्मेधा रूपमसि वरुणो नाम बृहस्पतेराधिपत्ये प्रजां मेधा ऋतमसि सत्यन्नामेन्द्रस्याधिपत्ये क्षत्रं मेधा भूतमसि भव्यन्नाम पितॄणामाधिपत्ये पामोषधीनां गर्भं धारतस्य त्वा व्योमनरतस्य त्वा विभूमनरतस्य त्वा विधर्मणरतस्य त्वा सत्यायर्तस्य त्वा ज्योतिषे प्रजापतिरविराजमपश्यत्तया भूतं च भव्यं चासृज तथा वृषभ्यस्तिरो तथा ताञ्जमदज्ञस्तपसा पश्यत्तप तया वै स पृष्णीन् कामान् असृजत तत्पृष्णीनां पृष्णित्वं यत्पृष्णयो गृह्यन्ते पृष्णीनेव तैः कामान् यजमानो वरुन्धे
वायुरसि प्राणो नामेत्याह प्राणापानावेवावरुन्धे चक्षुरसि श्रोत्रन्नामेत्याहायुरेवावरुन्धे रूपमसि वर्णो नामेत्याह प्रजामेवावरुन्धे रतमसि सत्यन्नामेत्याह क्षत्रमेवावरुन्धे भूतमसि भव्यन्नामेत्याह पशवो वा अपामोषधीनां गर्भः पशूनेवावरुन्धगे तद्वै पुरुषं वरितस्तदेवावरुन्धरतस्य त्वा व्योमनगित्याहेयं वा ऋतस्य व्योमेमामेवाभिजयत्यर्तस्य त्वा विभूमनगित्याहान्तरिक्षं वा ऋतस्य विभूमान्तरिक्षमेवाभिजयत्यर्तस्य त्वा विधर्मणगित्याह द्यौर्वा ऋतस्य विधर्मदिवमेवाभिजयत्यर्तस्य त्वा सत्यायेत्याह दिशो वा ऋतस्य सत्यं दिशजेवाभिजयत्यर्तस्य त्वा ज्योतिष इत्याह स्वर्गो वै लोकऋतस्य ज्योतिस्वर्गमेव लोकमभिजयत्येतावन्तो वै देवलोकास्तानेवाभिजयति दश संपद्यन्ते दशा अक्षरा विराडन्नं विराट् विराज्येवान्नाद्ये प्रतिष्ठति देवा वै यद्यज्ञेन नावारुन्धत तत्परैरवारुन्धत तत्पराणां परत्वं यत्परे गृह्यन्ते यदेव यज्ञेन नावरुन्धे तस्यावरुद्ध्येयं प्रथमं गृह्णातीममेव तेन लोकमभिजयति यन्द्वितीयमन्तरिक्षं तेन यन्तृतीयममुमेव तेन लोकमभिजयति यदेते गृह्यन्त येषां लोकानामभिजित्य उत्तरेष्वः समुतोर्वाञ्चो गृह्यन्तेऽभिजित्यैवेमान् लोकान् पुनरिमं लोकं प्रत्यवरोहन्ति यत्पूर्वेष्वः स्वितः पराञ्चो गृह्यन्ते तस्मादितः पराञ्च इमे लोका यदुत्तरेष्वः समुतोर्वाञ्चो गृह्यन्ते तस्मादमुतोर्वाञ्च इमे लोकास्तस्मादयातयाम्नो लोकान् मनुष्यावुपजीवन्ति ब्रह्मवादिनो वदन्ति कस्मात् सत्यादध्यवोषधयः सम्भवन्त्योषधयो मनुष्यानामन्नं प्रजापतिं प्रजा अनुप्रजायन्त इति परानन्विति ब्रूया यद्गृह्णात्यद्भ्यस्त्वौषधीभ्यो गृह्णामीति तस्मादध्यवोषधयः सम्भवन्ति यद्गृह्णात्योषधीभ्यस्त्वा प्रजाभ्यो गृह्णामीति तस्मादोषधयो मनुष्यानामन्नं यद्गृह्णाति प्रजाभ्यस्त्वा प्रजापतये गृह्णामीति तस्मात् प्रजापतिं प्रजा अनुप्रजायन्ते प्रजापतिर्देवासुरान् सृजत तदनु यज्ञो सृजत यज्ञं छन्दाकुं सदे विश्वं चोव्यक्रामन् सोऽसुराननु यज्ञोपाक्रामद्यज्ञं छन्दाकुंसि ते देवा अमन्यन्तामीवागिदमभूवन यद्वा अदमभूवन यद्वयग्स्मगिति ते प्रजापतिमुपाधावन् सोऽब्रवीत् प्रजापतिश्छन्दसां वीर्यमादाय तद्वः प्रदास्यामीति छन्दसां वीर्यमादागततेभ्यः प्रायच्छत्तदनछन्दाकस्यपाक्रामं छन्दाकुंसि यज्ञस्ततो देवा अभवन् परासुराय एवं छन्दसां वीर्यं वेदाश्रावजास्तश्रौषड्यजये गजामहे वषट्कारो भवत्यात्मना परास्य भ्रातृव्यो भवति ब्रह्मवादिनो वदन्ति कस्मैकबद्धरुजुराश्रावयतीति छन्दसां वीर्याजेति ब्रूजाते तद्वै छन्दसां वीर्यमाश्रावजास्तश्रौषड्यजये गजामहे वषट्कारो य एवं वेद स वीर्यैरेव छन्दोभिरर्चति यत्किञ्चार्चत यदिन्द्रो वृत्रमहन्नमेध्यन्ताद्यद्यति न पापपतमेध्यन्त तथकस्मादिन्द्रो यज्ञ आसग्रस्थातोरित्याहुरिन्द्रस्य पादेशा यज्ञजातनोर्यद्यज्ञस्तामेव तद्यजन्तिके एवं वेदोपैनं यज्ञो नमति युर्दा अग्ने हविषो जुषानो घृतप्रतीको घृतयो निरेथि घृतं पीत्वा मधुचारुकव्यं पितेव पुत्रमभिरक्षतादिमम् आवृश्यते वा एतद्यजमानोऽग्निभ्याङ्गदेन यो श्रुतं कृत्याथान् यत्रावभृतमवैत्या युर्दा अग्ने हविषो जुषान इत्यवभृतमवैत्यञ्जुहुजादाहुत्यैवेनौ शमयजनार्त्यमार्च्छति यजमानो यत्कुसीदमप्रतीत्तं मजयेन यमस्य बलिना चरामि इहैव सन्निरपतये तदेतत्तदग्ने अनृणो भवामि विश्वलोपविश्वदापस्य त्वा सञ्जहों यग्धादेको हुतादेकः समसनादेकः तेनः कृण्वन्तु भेषजगोंसदस्सहोपरेण्यम् अयन्नो नभसा पुरस्सग्स्थानो अभिरक्षतो गृहाणामसमर्त्यै बहवो नो गृहा असन् सत्वन्नो नभसस्पत ऊर्जन्नो धेहि भद्रजा पुनर्नो नष्टमाकृति पुनर्नो रजिमाकृति देवसग्स्थानदहस्रपोषस्येषु शेषनो रास्वाज्यानिकुं राजस्पोषकुं सुवीर्यगुं अंवत्सरेणागस्वस्तिम् अग्निर्वाव यम इयं यमीकुसीदं वा एतद्यमस्य गजमानमादत्ते यदोषधीभिरवेदिग्स्तृणादि यदनुपौष्यप्रजायाद्ग्रीवबद्धमेन ममुष्मन् लोकेनेनीयेरण यत्कुसीदमप्रतीत्तं मयीत्युपौषधी हैवसन यमं कुसीदं निरपदायारणस्य वर्गं लोकमेति यदि मिश्रपिबचरेदञ्जलिनासक्तून् प्रदाव्ये जुहुजा देश वा अग्निर्वै ईश्वानरो यत्प्रदाव्यस्य एवैनग्गस्वदयत्यह्नां विधान्यामेकाष्टकायामपोपञ्चतुश्शरावं पक्त्वा प्रातरेतेन कक्षमुपौषेद्यदि दहति पुण्यसमं भवति यदि न दहति पापथवमेतेन हस्मवारिषयः पुरा विज्ञानेन दीर्घसत्रमुपयन्ति यो वा उपद्रष्टारमुपश्रोतारमनुख्यातारं विद्वान् यजते सममुष्मिन् लोकगिष्टापूर्तेन गच्छतेऽग्निर्वा उपद्रष्टा वायुरुपश्रोतादित्योऽनुख्याता तान् च एवं विद्वान् यजते सममुष्मिन् लोकगिष्टापूर्तेन गच्छते यन्नो नभसा पुर इत्याहाग्निर्वै नभसा पुरो ओग्निमेव तदाहि तन्मे गोपाजेति
सत्वन्नो नभसस्पतगित्याह वाजुरवै नभसस्पतिर्वाजुमेव तदाहि तन्मे गोपायेति देवसर्गस्फानेज्ञाः सुवा आदित्यो देवसर्गस्फान आदित्यमेव तदाहि तन्मे गोपायेति एतं युवानं परिबोधदामि तेन क्रीडन्तीश्चरतप्रियेण मानश्शाप्तजनुषा सुभागा राजस्पोषेण समिषामदेम नमो महिं न उत चक्षुषे ते मरुतां पितस्तदहं गृणामि अनुमन्यस्व सुगजागजामदुष्टं देवानामिदमस्तु हव्यं देवानामेष उपनाः आसीदपां गर्भ ओषधीषुन्यक्तः सोमस्य द्रप्समवृणीतपूषा बृहन्नद्रिरभवत्तदेशां पिता वत्सानां प्रतिरक्षजानामथो पितामहतां गर्गराणां वत्सो जराजो प्रतिधुक्पीयूष आमिक्षामस्तु कृतपस्करेतः त्वां गावो वृणतराज्याय त्वागुंहवन्तमरुतस्वर्गाः वर्ष्मन् क्षत्रस्य कुकुभशश्रजानस्ततो न उग्रोभ्यजापसूनि यर्ध्येन वाजेश पशुना गजते यत्रैतयस्यैतानि न क्रियन्ते येषः त्वयि समर्थेन गजते यस्यैतानि क्रियन्ते सूर्यो देवोऽति विशुद्धो धाता क्षत्राय वायुः प्रजाभ्यः बृहस्पतिस्त्वा प्रजापतये ज्योतिष्मतीं जहोतु यस्यास्ते हरितो गर्भोऽथो जोनिर्हिरण्यजी अंगान्यहृता यस्यैतान् देवैः समजीगमम् आवर्तनवर्तजनिनिवर्तनवर्तजेन्द्रनर्दबुध भूम्याः शतस्रः प्रतिशस्ताभिरावर्तजा पुनः वितेभिनद्मितकरीं विजोनिं विगवीन्यौ विमातरं च पुत्रं च विगर्भं च जरायु च बहिस्ते अस्तु बालिति रुद्रप्सो विश्वरूपगिन्दुः पवमानो धीर आनन्दगर्भम् एकपदी द्विपदी त्रिपदी चतुष्पदी पञ्चपदी षट्पदी सप्तपद्यष्टापदी भवनानुप्रथता विस्वाहा महीद्योः पृथिवी च नरं यज्ञं मिमिक्षतां प्रदान्नो भरीमभिः इदं वामास्ये हविः प्रजमिन्द्रा बृहस्पती उक्थं मदश्च शस्यते अजं वां परिषिच्यते सोम इन्द्रा बृहस्पती चारुर्मदाय पीतदे अस्मे इन्द्रा बृहस्पतिरगिन्धत्तकुं शतग्विनं श्वावन्तकुं सहस्रिणं बृहस्पतिर्नः परिपातु पश्चादुदोत्तरस्मादधरादघायोः इन्द्रः पुरस्तादुतमध्यतो नः सखा सखिभ्यो वरिवः कृणोतु विते विश्वग्वाददूतासो अग्ने भामासः शुचे श्रुतयश्चरन्ति तुविं रक्षासो दिव्यानवग्वावनावनन्ति धृषता रुजन्तः त्वामग्ने मानुषीरीडते विशोहोत्राविदं विविचिकुं रत्नधातमं गुहासन्तकुं सुभग विश्वदर्शदन्तु विश्मनसकुं सुगजङ्घृतश्रियं धाता ददातु नो यमीशानो जगतस्पतिः सनः पूर्णेन वावनत् धाता प्रजाजा उत राज ईशे धातेदं विश्वं भुवनं जजान धाता पुत्रं यजमानाय दाता तस्माउ हव्यं कृतवद्विधेम धाता ददातु नो रयिं प्राचीं जीवातुमक्षितां वयं देवस्य धीमहि सुमतिगुं सत्यराथसः धाता ददातु दाशुषे वसूनि प्रजाकामाय मेधुषे दुरोणे तस्मै देवा अमृताः संयजन्तां विश्वे देवासो अदितिः सजोषा आह अनुनोद्यानुमतिर्यज्ञं देवेषु मन्यताम् अग्निश्च हव्यवाहनो भवतां दाशुषे मयः अन्विदनुमते त्वं मन्यासि सिञ्चनः कृधि कृत्वे दक्षाय नो हि नो प्रण आयुगुं शितारिषः अनुमन्यतामनुमन्यमाना प्रजावन्तगुं रजमक्षीयमाणं तस्यैव जगुं ह्येटसीमापि भूमसा नो देवी स्वहवा शर्म यच्छतु यस्यामिदं प्रतिशि यद्विरोचतेऽनुमतिं प्रतिभूषन्त्यायवः यस्या उपस्थवृर्वन्तरिक्षकुं सा नो देवी स्वहवा शर्म यच्छतु राकामहकुं स्वहवाकुं सुष्ठुतीहुवे शृणोतु नः सुभगा बोधतत्मना सीव्यत्वपस्सूच्याच्छिद्यमानजाततातु वीरकुं शतदाय मुख्यं यास्ते राके सुपतगः सुपेशसो याभिर्ददासि दाशुषे वसूनि ताभिर्नो अद्य सुमना उपागहि सहस्रपोषकुं सुभाग्येरराणा सिनीवालयासु पाणिः कुहु महगुं सुभगा आं विद्मनापसमस्मिन् यज्ञे सुहवा आञ्जोहवीमि सा नो ददातु श्रवणं पितॄणां तस्या आस्ते देवि हविषा विधेम कुहुर्देवानामृतस्य पत्नी हव्यानो अस्य हविषश्चिकेतु सन्दाशुषे किरतु भूरिवामगो रायस्पोषं चिकितुषे दधातु तृतीयकाण्डे तृतीयः प्रश्नः समाप्तः। ओम